आहात्वा रथं यथोदये सुम्नाय वर्तयामसी तुविपूर्मिमृतीषहमिन्द्रशविष्ठसल्पतेहे तुविशुष्म तुविक्रतो शचीवो विश्वयामतेः आपप्राथमहित्वनाः यस्य ते महिनामः परिज्ञायन्दमीयतु हस्तावज्रं हिरण्ययम् विश्वानरस्य वस्पतिमनानतस्य शवसः एवैश्च चर्षणीनामूतीहुवेरथानाम् अभिष्टये सदावृधं स्वर्मीळेषु यन्नरा नानाहवन्द ऊतये परोमात्रमृचीषममिन्द्रमुग्रं सुराधसम् ईशानं चिद्वसूनाहं तन्तमिद्राधसे मह इन्द्रं चोदामि पीतये यः पूर्व्यामनुष्टुतिमीशे कृष्टीनानृतु नयस्यते शवसानसख्यमानं शमर्त्या न किश्शवांसिते न शल् तवोतासस्त्वायुजाः पशुसूये महद्धनम् येम पृत्सुवज्रिवाः तन्त्वा यज्ञेभिरीमहे तङ्गीर्भिर्गिर्बणस्तमाः इन्द्रयथा चिदाविथवाजेषु पुरुमाहाय्यं यस्य तेः स्वादुसख्यं स्वाद्वीः प्रणीतिरद्रिवा यज्ञो विदन्तसाहाय्या उरुणस्तन्वेतन उरुक्षयायनस्कृधीः उरुणोयन्धि जीवसे उरुन्नृभ्य उरुङ्गव उरुम्रथाय पन्थां देववीतिं मनामहेः उपमा षड्वाः द्वा नरः सोमस्य हर्ष्याः तिष्ठन्ति स्वादुरातया रुद्राविन्द्रोत आददे हरी ऋक्षस्य सूनवी आश्वमेधस्य रोहितः सुरथ आतिथिद्वेः स्वभीषूरार्क्षेः आश्वमेधे सुपेशसः षळश्व आतिथिद्व इन्द्रो ते वधूमतः स चापूतक्रतौ सनम् ऐषु चेतद्वृषण्वत्यन्तरिर्ज्रेहेष्वरुषी स्वभीषु कशावती न युष्मे वाजबन्धवो निनिथसुश्चनमर्त्या अवद्यमधिदीधरल्